देवेशी दंधनी दे दिशा दहरा दशरूपिनी प्रतिभं मुख्य रागा दधिवि मंधर पूजिता कलात्मिका करामा भ्रा काम्यारा पदिनोथी सचामर रमावानी सभ्य दक्षिण सेविता आदि शक्ति आत्मा परमा पावना दधि अनेक कोटि ब्रह्मांड जननी दिव्य विग्रहा त्रिपुरात्रि च गद्वन्द्या त्रिमूर्ति त्रुदशेश्वरी त्र्यक्षरीव्यगन्धाढ्या सिन्दूरतिलगाञ्जिता उपाशैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा अवरदावादधीश्वरीद्या ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणि लोपामुद्रार्चिता लीला ब्रह्माण्डमण्डला अदृश्यादिश्य विज्ञा त्रिवेद्यवर्जिता योगिनी योगदायुद्या योगानन्दायु गन्धरा इच्छाशक्तिज्ञानशक्ति क्रियाशक्तिस्वरूपिणि सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजायिनी एकागिनी वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दाव भाषारूपा बृहत्सेना भावाजिता भाव भाव सुधारभ्य सुभगिरी शोभना सुलभागतिः

सरस्वती शास्त्रमयी गुहाबागुह्यरूपिणि सर्वोपाधिता सदा शिवपतिप्रदा मधुमीमहि गणाध्य कोमला गुरुप्रिया स्वतन्त्रे श्री दक्षिणामूर्तिरूपिणिसमाराध्या शिवज्ञानप्रदायिनि

रोगपर्वतदम्भोणेर् मृत्युधारुकुभारिका महेश्वरी महाकाळे महाकासा महासना अपर्णा चण्डिका चण्डमुण्डा सुरनिशोदिनी चराचरात्मिका सर्वलोके श्रीविश्वधारिणी त्रिवर्गधात्री त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जभा पुष्पनिभाकृतिः गोधावधि ज्योतिधर यज्ञरूपा प्रियम्ब्रत नराराध्या दुरादर्श पाडली कुसुमप्रिया महाधी मेरु निलया मन्तार कुसुमप्रिया वीर आराध्य विरा ध्रुवा बिरजा विश्वतोमुखी प्रदीप्त रुमाबर आशा प्रादा प्राणरूपिणी

ुन्दामुक्तिनिलया मूलविग्रहरूपिणि भावज्ञा भवतिनिन्दः सारा शास्त्रसारा मन्त्रसारा तनोदरि उदारकीर्तिरुद्धामवैभवावर्णरूपिणि जन्ममृत्युजराश्रान्तिदायिनि सर्वो वंश निर्घुष्टा शात्यपीतकलात्मिका गम्भीरागनाथस्ता गर्भितागान कल्पनारहिता काष्ठा कान्तार्थविग्रहाक्ता कलकताटङ्का लीला विग्रहधारिणि अन्तर्मुखसमाराध्या बहिर्मुख सुदुर्लभा त्रयी त्रिवर्गनिरया तिष्ठा त्रिपुरमालिनी निरामया निरालम्बा स्वात्मा रामा सुता श्रुतिः संसारपङ्कनिर्मज्ञकर्त्री यजमानस्वरूपिणि धर्माधारा धराध्यक्षा धन धान्यधिनि विप्रिया विप्ररूपा विश्वभ्रमणकारिणि विश्वग्रासा विद्रुमाभा वैष्णवीविष्णुरूपिणि अयो निर्णयो कूटस्थातुलरूपिणि वीरगोष्ठिप्रिया वीरा नैष्कर्म्यादरूपिणि

वज्रनी वामदेश्वरी पञ्चयज्ञप्रिया पञ्चप्रेदमञ्जादिशायिनी पञ्चमी पञ्चभूदेसी पञ्चसंख्याबजारिणी शास्त्रवती शास्त्रदैश्वर्या सम्मदासंभू मोहिनी धराधरसुता धृ

अभ्यासाधिशयज्ञाता ूर्तिरध्वादीपिका अभ्या आपालोपगीता शर्वानुल्लङ्घ्यशासन श्रीचक्रराजनिलय श्रीमत्त्रिपुरसुन्दरी श्रीशिवा शिवशक्त्यैक्यरूपिणी गणिताम्बिका श्रीशिवा शिवशक्त्यैकरूपिणी शक्त्यैक्यरूपि एवं श्रीलितादेव्या नाम्भू इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे हयग्रीव अगस्त्यसंवादे श्रीललितासहस्रनामस्तोत्रं सम्पूर्णम् ॐ नमो भगवत्यै मूगाम्बिगायै